नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थम् सर्वालङ्कारयुक्तं नवघनरुचिरं संयुतं चाग्रजेन भद्रायाः वामभागे रथचरणजूतं ब्रह्मरुद्रेन्द्रवन्द्यं वेदानां सारमीशं स्वजनपरिवृतं ब्रह्मदारु स्मरामि ब्रह्मदारु स्मरामि ब्रह्मदारु स्मरामि। चतुर्भुजो जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो देवगर्भश्चन्द्रसूर्यविलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः। कम्बुपाणिः चक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शक्रो भूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः। तार्क्ष्योऽध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यरिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः। श्रीरामः सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णुर्प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महाजशः महर्षिः कपिलाचार्यो लोकचारी सुरोहरिः।
पद्मपत्र विशालाक्ष पद्मगर्भ परो हरि पद्महस्तो देवपालो दैत्यारी दैत्यनाशनः चतुर्बाहुश्चतुरानन सेवितः पद्महस्तश्चक्रपाणि शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथः प्रीतिदश्च सर्वदेवा प्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्र सूर्य विलोचनः गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधिः प्रजापतिः भृगुपति भार्गवो नीलसुन्दरः जोगमाया गुणारूपो जगज्जोनीश्वरो हरिः आदित्यः प्राणयोद्धारी आदौ संसारपालकः कृपाविष्टः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतापतिर्ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जडस्थितः ब्रह्म विष्णु दृष्टिपालः परमोऽमृतदायकः परमानन्दसम्पूर्णः पुण्यदेहः परायणः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियः महामूर्तिर्विश्वमूर्तिर्महाबुद्धिपराक्रमः सर्वबीजार्थचारी च द्रष्टवेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुताङ्पतिः मनोबुद्धिरहङ्कार कामाद्रिक्रोधनाशनः
ब्रह्म बृहद् ब्रह्म स्थूल ब्रह्म सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतस्य भूपतिः दुर्गपालः क्षेत्रनाथो रतीशो रतिनायकः बलि विश्व बलाचारी बलदो बलि वामनः दरः सहस्रचन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमपाश्च स्वाहाकारः स्वधाकारः मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो बृहरिः नरपालकः वनमाली देहधारी पद्ममाली विभूषणः मल्लिकामालधारी च जातिज्योति प्रियः सदा बृहत्पीता महापीता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बलो राज्ञं माङ्गल्यं सर्वमङ्गलः सर्वबलो देहधारी राज्ञं च बलदायकः नानापक्षी पतङ्गानां पावनो परिपालकः वृन्दावन विहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः सत्त्वं रजस्तमो बुद्धिरहङ्कार परोपिता आकाशङ्गः रविः सोमो धरित्री धरणीधरः निश्चिन्तो योगनिद्रश्च कृपालुः देहधारकः सहस्रशीर्षः श्रीविष्णुः